शांति शांति। ओम तदंगा सर्वसूक्ताभिषेचनं करिष्ये। ओम सप्तस्वप्नादिकरणे सर्वं निष्पापयामः आसूर्यमन्यान् स्वापयुञ्जोषञ्जा क्रियादहम् अजगरो नाम सर्पसर्पिरविशो महान् तस्मिन् हि सर्पस्वधिदस्तेन स्वास्वापयामसि सर्पसर्पो जगरसर्पिरविशो महान् तस्य सर्पात् सिन्धवस्तस्य गाधमशीमहि सर्पसर्पो जगरसर्पिरविशो महान् तस्मिन् हि सर्पस्वधिदस्तेन स्वास्वापयामसि। ओम कालिको नाम सर्पो नमनः सहस्रभनः यमुनकृदेहसो जातो नारायणवाहनः अजगरो नाम सर्पसर्पिरविशो महान् तस्मिन् हि सर्पस्वधिदस्तेन स्थापयामसि कर्कोटको नाम सर्पो यो दृष्टिः विष उच्यते तस्य सर्पस्य सर्पत्वं तस्मै सर्पनमोऽस्तुते। नमो अस्तु सर्पेभ्यो एके च पृथिवीमनो ये अन्तरिक्षे ये द्विविधेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषां सुविधकृदन्तेभ्यः सर्पेभ्यो नमः। ओम निघृष्वैर समायुधैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्विभ्राष्टिवसनः वायुश्वेतजगद्रुगः संवत्सरो विषुवर्णैः नित्यास्तेन जरास्तव सुब्रह्मण्यो गुं सुब्रह्मण्यो गुं सुब्रह्मण्यो। ओम स्वप्नस्वप्नादिगतये सर्वं निष्पामया पुनः आसूर्यमन्यान् स्वावयुञ्जो ओषुञ्जः क्रियादहम् अजगरो नाम सर्पसर्पिरविशो महान् तस्मिन् हि सर्पस्वधिदस्तेन स्वास्वापयामसि सर्पसर्पो जगरसर्पिरविशो महान् तस्मिन् हि सर्पस्वधिदस्तेन स्वास्वापयामसि सर्पसर्पो जगरसर्पिरविशो महान् तस्मिन् हि सर्पस्वधिदस्तेन स्वास्वापयामसि अजगरो नाम सर्पो यो दृष्टिः विष उच्यते तस्य सर्पस्य सर्पत्वं तस्मै सर्पनमोऽस्तुते। नमो अस्तु सर्पेभ्यो एके च पृथिवीमनो ये अन्तरिक्षे ये द्विविधेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषां सुविधकृदन्तेभ्यः सर्पेभ्यो नमः। ओम निघृष्वैर समायुधैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्विभ्राष्टिवसनः वायुश्वेतजगद्रुगः संवत्सरो विषुवर्णैः नित्यास्तेन जरास्तव सुब्रह्मण्यो गुं सुब्रह्मण्यो गुं सुब्रह्मण्यो। ओम निघृष्वैर समायुधैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्विभ्राष्टिवसनः वायुश्वेतजगद्रुगः संवत्सरो विषुवर्णैः नित्यास्तेन जरास्तव सुब्रह्मण्यो गुं सुब्रह्मण्यो गुं सुब्रह्मण्यो। ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभौमि विश्वतो भूत्वा अग्नितिष्ठदशाङ्गुलं पुरुषैवेदं सर्वं यद्भूतं यच्च भव्यं उदामृतस्येषानः यदन्नेनातिरोहति एतावानस्य महिमान् अतो ज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्धौते पुरुषः पादोऽस्येह भवान् पुनः ततो विश्वं विक्रामतो शासनानशनेभिः तस्मात् विराजजायत विराजोऽधिपुरुषः तदादोऽद्यरिच्छत पश्चाद्भोग्नथो पुरः यत्पुरुषेण हविषः देवायिग्मनुमदा वसन्तो अस्यादिराज्यं ग्रीष्मैभ्यशरद्भिः सप्तास्यासन्ददयः त्रिसप्ततमिदः कृताः देवायिज्ञं तन्वानाः अबद्धन् पुरुषं वशुं तयज्ञं परेषि प्रोक्षन्नो पुरुषञ्जानमकृतः तेन देवायजन्त साध्यानुशयश्चये तस्माद्यज्ञात् सर्वोदः संभृतं कुशलाज्यं पशोस्ताविश्यक्रेवायुव्यानो आरण्यानुगाम्याश्रये तस्माद्यज्ञात् सर्वोदः अजस्तामादिज्ञे छन्दागुंयज्ञे तस्माद् यजस्तस्मादजायत तस्मादश्वाजायन्त एके चोभयादतः नाभो हरिज्ञे तस्माद् जावयः यत्पुरुषं यदुः त्रिधा विकल्पयन् मुखं किमस्य गो बाहु तावूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुदस्य वैश्यः पद्भ्यागो शूद्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखान्द्रश्चाग्निश्च प्राणाद् वायुर्जायत नाभ्या आसीदन्तरिक्षं शीर्ष्णो ज्योत्समवर्तत तद्भ्यां भूमिदेहः श्रोत्रादो तथा लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तमो आदित्यवर्णं नमस्वारे सर्वाणि रूपाणि विचित्य धीरः नामा धारापुरस्तादिमुदाजहार चक्रप्रविद्वान्वयशदस्रः तमेवं विद्वानमृत एव भवति नान्यः पन्थाय नायुज्यते यज्ञेन यज्ञमयजन्देवाः तानि धर्माणि प्रधान्यासन् ते हनागं महिमानः सृजन्ते यत्र पूर्वे साध्याः सन्ति देवाः। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावः जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वमुरुजानः अश्वपूर्वामृतमध्यामस्तिनाथप्रबोधिनीं यं देवीमुपक्वये श्रीर्मा देवेतिषदां तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां मत्मरणान्तानोपक्वये श्रियं चन्द्रां प्रभासायै साज्वलन्तीं श्रीर्लोके देवदुष्टामुदारां तां पत्नीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण श्रुतां वामृणे आदित्यवर्णेर्वधोदियागो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि दवसानुदन्तुमा यान्तरायाश्रवाक्या अलक्ष्मीः उभयतुमान् देवजगात्कीर्तिशमनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं दातु मे क्षुद्विपासावधान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नद मे गृहात् गन्धद्वारां दुराधरिषामित्यपुष्टाङ्गरीषिणीः ईश्वरीकुं सर्वभूतानां ताम्योपक्वये श्रियम् श्रीर्मे भजत लक्ष्मीर्मे नश्चित मनदकाममागोदिमाय सत्यमशीमहि पशूनां लोकमन्नस्य मयि श्रेष्ठगिदायशः कर्दमेन प्रजा भूतामयि सम्भवकर्तमान् श्रीं वासे मे कुले मातरं पद्मालिनीम् आवश्रयन्तु स्निग्धानि चिक्लीतवसने गृहे यदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णामेयं वारिणीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्राय करिणीं निष्कृपिङ्गलां पद्मालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभोदङ्गावो दास्योश्वान् विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ यस्ते मन्यो विदद्वज्रसायिकसः ओजः पुष्यति विश्वमानुषगो सा यामदा स्मार्यन्त्वया या सहस्कृतेन सहसा सहस्रदा मन्युरिन्द्रो मन्युरेवासदेव मन्युर्होतावरुणो जातवेदाः मन्युं विषयीरते मानुषीर्याः पाहिनो मन्यो तपसा जोषाः अभीः मन्यो तपस्त्रीयां तपसा विजा विदहि शत्रूणो अमित्रः वृत्रहागस्वादश्वावशून्याभरात्मन्नः त्वं हिमन्योऽभूत्योगा स्वयं भूर्भामोः अभिमादिशाः विश्वजनिस्सविस्सः वानस्मास्वजप्रतनासुदेः भागस्तनवपरे दोस्मितव कृत्वा रविशस्य प्रेतः तन्द्वा मन्योकृजिराहं स्वातनोर्बलदेयाः इमेः अयन्ते मे हर्वाङ्गदेजेन सवरेश्वरायः मन्यो वज्रन्नभिमामावृत्स्वानावृस्योर्दवोऽध्यापेः अभिप्रेः दक्षिणतो भवामेधा रुद्राणि सिंहना भूरि जोऽपि निर्धरणमोद्भोग्रमुभां शुप्रथमाभिभाव त्वया मन्यो सर्वमादन्तोरुषमानासोदयदामृत्वः तिग्नेशवायुधांशयानाभिप्रयन्तु नरो अग्निरूपाः अग्निरिवन्योतिशरसहस्रतेन निर्नस्वरे उदयेधि हत्वायुर्निवयस्वेदो जोमिमानो विमृधो ऊर्ध्वस्व सहस्रवन्यो अभिमातिमस्मे रुजन् रुणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजोरण्वारुरुद्धे वशीवशन्नयसेकयत्वम् एको बहुनामसि मन्यवेदितोऽपिशं विषयुधये संशयाधि अकृतरुक्त्वया यावयन्त्यवन्तं घोषं विजयाय कृण्महे विजयशकुन्द्र इवानवब्रभोऽस्माकं मन्यो आदिभावेह पर्यन्ते नाम सहयविणीमसविद्मादमुत्संयता अभूता अभूद्यथा जावज्रसायिकसो विवर्ष्य विभूतोत्तरं कृत्वा नो मन्यो सामेद्ये दिमः धनस्य पुरोहितं सृजि संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वर्णश्च मन्यो भ्यं दधानाहृदयेषु शत्रवप्राजिदासो अपर्णयन्तां धन्मनागा धन्मनाञ्जयेम धन्मना तीव्रा समतो जयेम धनुशत्रोरपगामं कृणोतु धन्मना सर्वाः प्रदिशो जयेम शान्ता पृथिवीशुमन्तरिक्षं द्योर्नो देव्यभयन्नोऽस्तु शिवादिशं प्रदिशो उद्दिशो नापो विश्वतः परिपान्तु सर्वतः शान्तिः आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत्प्रचोदयात् सूर्यपुत्र्यै च विद्महे हनुमत्पत्न्यै च धीमहि तन्नः सुवर्चरा प्रचोदयात् ॐ जातवेदसे सुनवाम सोमवरातीतो निदहातिवेदः सनः परुषत् दुर्गानि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं गणभरेषु दुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयामप्योऽस्मान् दुर्गाणि विश्वाः ऊष्यपृथ्वी बहुलानो उर्वी भवातो गायधनयाविहयोः विश्वारिणो दुर्गः जातवेदः सिन्धुं ननाव दुरितादिपरिषि अग्ने त्रिवन्मनसा गृणानो अस्माकं बोध्यपितातनूनाः
उदराजितगुं सामानमुग्रमग्निगुं हुग्रमुर्वाचतस्थाद् सरः परुषति दुर्गान् विश्वाक्षावद्देवो अदुदुर्गाद्यग्निः प्रत्नोषिकमेद्योद्धरेषदाचहोदानव्यशदत्सि स्वाञ्चाग्नेदनुपं विप्रये स्वास्मभ्यञ्च सौभगमायजस्वा गोभिर्जिष्टमयोनिषक्तं दवेन्द्रविष्णोर्वसञ्चरेम नागस्य वृष्टमभिदं वसानो वैष्णवी लोक ह्यमादयन्दान् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ निहृष्वैः समायुधैः कालेन हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्विभ्राश्रिवसनः वायुश्वेतसिकद्रुगः संवत्सरो विशुवर्णैः नित्यास्ते अनुचरास्तव सुब्रह्मण्यो गुं सुब्रह्मण्यो गुं सुब्रह्मण्यो ॐ देवस्य त्वादविदुप्रसवे अश्विनोर्बाहुभ्याम् उष्णोहस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसाया विञ्जामि देवस्य त्वादविदुप्रसवे अश्विनोर्बाहुभ्याम् उष्णोहस्ताभ्याम् सरस्वत्यै भैषज्येन वीर्यायान्नाद्याय विञ्जामि देवस्य त्वादविदुप्रसवे अश्विनोर्बाहुभ्याम् उष्णोहस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रीयशसे पदायाभिञ्जामि अर्यमनं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुगुं सरस्वतीगुं सवितारं च वाचिनोः सोमगुं राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिमुः देवस्य द्वादशविदुप्रसवे अश्विनोर्बाहुभ्याम् उष्णोहस्ताभ्यागुं सरस्वत्यै वाचो यन्दुर्यन्त्रेणाग्ने स्वासाम्राज्ये नाभिञ्जामीन्द्रस्य बृहस्पतेः स्वासाम्राज्ये नाभिञ्जामि ॐ निशसादुर्धृतव्रतो वरुणः अस्त्याः स्वा साम्राज्याय सुक्रतुः देवस्य त्वासविदुप्रसवे अश्विनोर्बाहुभ्याम् उष्णोहस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रेयशसे पदायाभिञ्जामि स्वामिनः हिरण्याभिषेकोऽस्तु सुवर्णाभिषेकोऽस्तु साम्राज्यपट्टाभिषेकोऽस्तु श्रीसाङ्गसुगुरुवार उमामहेश्वरस्वामिने नमो नमः श्रीसाङ्गसुगुरुवार उमामहेश्वरस्वामिने नमो नमः हिरण्याभिषेकोऽस्तु सुवर्णाभिषेकोऽस्तु साम्राज्यपट्टाभिषेकोऽस्तु वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रेकं समर्पयामि श्रेष्ठाय नमः वेदं समर्पयामि रुद्राय नमः आभरणं समर्पयामि कालाय नमः गन्धां धारयामि कलविकरणाय नमः धवलाक्षदान् समर्पयामि बलविकरणाय नमः इति बिल्वदलं समर्पयामि बलाय नमः धूपम् ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च अच्छित्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् ॐ निहृष्वैरसमायुधैः कालैर्हरित्वमापन्नैः इन्द्रायाय सहस्रयोगिर्विभ्राष्टिवसनः वायुश्वेतसिकदृगः संवत्सरो विशुवर्णैः नित्यास्ते अनुचरास्तव सुब्रह्मण्यो गुं सुब्रह्मण्यो गुं सुब्रह्मण्यो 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 ॐ ओम त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं प्रियागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासाय कालभैरवदर्शनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् ॐ निधनपतये नमः ॐ निधनपदान्तिकाय ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः ॐ एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम् ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः वामदेवाय नमः विरूपाक्षाय नमः गवत्रे नमः नो निरलोहिताय नमः शङ्कराय नमः शूलपाणे नमः खड्वाङ्गे नमः विष्णुवल्लभाय नमः श्रीविष्णाय नमः अंबिकानाथाय नमः श्रीकण्ठाय नमः भक्तवत्सलाय नमः भवाय नमः शर्वाय नमः लोकेशाय नमः
श्रीकंठाय नमः शिवाप्रियाय नमः उग्राय नमः कपालाय नमः कामालय नमः धकासुरसूताय नमः गंगाधराय नमः लालाक्षाय नमः कालकालाय नमः कृपानिधे नमः भीमाय नमः बृहस्पताय नमः मुखवाणये नमः जटाधराय नमः कैलासवासिने नमः कवचे नमः कठोराय नमः त्रिपुरान्तकाय नमः वृषांगाय नमः वृषभारूढाय नमः भस्मोद्धूलित विग्रहाय नमः सामप्रियाय नमः सर्वमयाय नमः त्रयीमूर्तयेश्वराय नमः सर्वज्ञाय नमः सोमसूर्याग्निलोचनाय नमः विषये नमः यज्ञमयाय नमः सोमाय नमः जगत्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः हिरण्यरेतसे नमः दुर्धर्षाय नमः गिरीशाय नमः नगाय नमः भुजंगभूषणाय नमः भर्गाय नमः गिरिधन्वने नमः गिरिप्रियाय नमः कृत्तिवाससे नमः पुराराधये नमः भगवते नमः प्रदादिवाय मृत्युंजयाय नमः सूक्ष्मधर्मे नमः जगद्व्यापिने नमः जगद्गुरवे नमः व्योमकेशाय नमः महासेन जनकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतपतये नमः स्नानवे नमः अहिर्बुद्धियाय नमः दिगंबराय नमः अष्टमूर्तये नमः अनेकात्मने नमः शात्विकाय नमः धरिग्रहाय नमः शाश्वताय नमः खंडपरशवे नमः जाय नमः भाषविमोचकाय नमः मृडाय नमः पशुपतये नमः देवाय नमः महादेवाय नमः अव्ययाय नमः पूजन्तविधे नमः व्यग्राय दक्षाध्वरहराय नमः दक्षाध्वराय नमः हराय नमः पूजन्तविधे नमः अव्यग्राय नमः सहस्राक्षाय नमः सहस्रपदे नमः सहस्रवाहवे नमः अपवर्गप्रदाय नमः तारकाय नमः श्रीपरमेश्वराय नमो नमः नानाविध परिमलपत्रपुष्पाक्षरपूजानीं समर्पयामि नानाविध परिमलपत्रपुष्पाक्षरपूजां समर्पयामि ओम निधनपद ओम भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः पशुपतये देवाय नमः ओम रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महादेव देवाय नमः भवस्य देवस्य पत्न्ये नमः शर्वस्य देवस्य पत्न्ये नमः ईशानस्य देवस्य पत्न्ये नमः पशुपतये देवस्य पत्न्ये नमः रुद्रस्य देवस्य पत्न्ये नमः उग्रस्य देवस्य पत्न्ये नमः भीमस्य देवस्य पत्न्ये नमः माधव देवस्य पत्न्ये नमो नमः नानाविध परिमलपत्रपुष्पाक्षरपूजां समर्पयामि वनस्पत्युद्भवे धूपमालाय नमः धूपमाघ्रापयामि बलाय नमः धूपमाघ्रापयामि बलप्रमथनाय नमः साक्षात् स्थापितप्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि अथ नैवेद्यं निवेदयामि ओम वामरे ओम सर्वभूतमनाय नैवेद्यं ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य अनन्तवासत्येन परिषिञ्जामि अवतमस्तु ओम दो सदानन्दसद्विवारः महेश्वर स्वामी नमो नमः भागं महानिवेदनपूर्वक तदे प्रतिमे महानिवेदन निवेदयामि ओम प्राणाय स्वाहा ओम वाणाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा सद्यो जातमुखाय स्वाहा ओम वामदेवमुखाय स्वाहा ओम तत्पुरुषमुखाय स्वाहा ओम घोरमुखाय स्वाहा ओम ईशानमुखाय स्वाहा देवं भगवान् ऊर्धाविधान्तरवस्तु रक्षाधासनीयं समर्पयामि मनोन्मनाय नमः ताम्बूलं समर्पयामि ताम्बूलचरणानन्तरं शुद्ध आचमनीयं समर्पयामि अथ नीराजं दर्शयामि ॐ घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः ॐ सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्य यामुखे दयामासं सुयामसि ॐ काशीपुरविनाशाय कामितार्थप्रदायिने मल्लिनाथसमेताय मल्लिनाथाय मङ्गलं श्रीसाङ्गरद्वारमामहेश्वरस्वामिने नमो नमः कर्पूरानन्दं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपदये हर हर महादेव हर ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः
सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तुतः शिवो ॐ नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ॐ न कर्मणा न प्रजया धनेन त्यागेन हिगे अमृतत्वमानशोः परेण नागं निहितं गुहायां विभ्राजे यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगात् यतयः शुद्धतत्त्वाः ते ब्रह्मलोके परान्तरोपरिमुच्यन्ति सर्वे तत्र पापं परमेश्वभूतयत्पुण्डरीकं पुरमध्यतग्स्थं तत्रापि दग्गणं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः श्रीसाङ्गसपरिवार उमामहेश्वरस्वामिने नमो नमः तव पादारविन्दयोः वेदोक्तं दिव्यसुवर्ण मन्त्रपुष्पाञ्जलिं समर्पयामि पदे पदे परिपूजयेभ्यः सर्वदा सद्योऽश्वमेधाधिपतिं ददाति त्वां सर्वापक्षे हेतुभूताः प्रदक्षिणान्ते वरदः करोमि अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष उमामहेश्वर रक्ष रक्ष परमेश्वर तद्रक्षणस्कारान् समर्पयामि ॐ पुनः पूजां जगरिष्ये चित्रमाच्छादयामि चामराभ्यां गीतं नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि यश्वानारोहयामि गजानारोहयामि नमस्तराजोपचार देवोपचार भक्तिविचार शक्तिविचार मन्त्रोपचार पूजां समर्पयामि ॐ भवाय देवान् शर्वाय देवान् ईशानाय देवान् पशुपते देवाय नमः रुद्राय देवान् उग्राय देवाय नमः भीमाय देवाय महादेव देवाय भवत्सदेव शिवज्ञे नमः शर्वस्य देव शिवज्ञे नमः ईशानस्य देव शिवज्ञे नमः पशुपते देव शिवज्ञे नमः रुद्रस्य देव शिवज्ञे नमः उग्रस्य देव शिवज्ञे भीमस्य देव शिवज्ञे महतो देव शिवज्ञे नमो नमः भवन् देवं दर्पयामि शर्वन् देवं दर्पयामि ईशानं देवं दर्पयामि पशुपतिं देवं दर्पयामि रुद्रं देवं दर्पयामि भीमं देवं भवस्य देव शिवज्ञे दर्पयामि शरवस्य देव शिवज्ञे दर्पयामि ईशानस्य देव शिवज्ञे दर्पयामि पशुपते देव शिवज्ञे दर्पयामि रुद्रस्य देव शिवज्ञे दर्पयामि उग्रस्य देव शिवज्ञे दर्पयामि भीमस्य देव शिवज्ञे दर्पयामि महादेव देव शिवज्ञे दर्पयामि दर्पयित्वा देधायक्तिभागोरे योगद्भुषायिने महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् तत्पुरुषाय विद्महे महादेवाय तन्नो रुद्रप्रचोदयात् ॐ आशास्ते यजमानानि रुद्रगायत्री जपेन भगवान् सर्वात्मकः सर्वं श्रीगणेश्वरार्पणमस्तु ॐ आशास्ते यजमानोऽसौ आदिराशास्ते सुप्रजात्ममाशास्ते श्रावणश्यामाशास्ते उत्तरान्देवयज्यामाशास्ते भूयो हविष्करणमाशास्ते दिव्यन्धामाशास्ते विश्वम्प्रियमाशास्ते दनेन विशाशास्ते तदस्मै देवारासनां लग्निर्देवो देवेभ्यो वणते वयमग्निर्मानुषाः इष्टञ्च वेदञ्च उभयजनोद्यावा पृथिवी अग्निस्कारान् एकतिर्वामस्येदञ्च नमो देवेभ्यः श्रीसाङ्गदपरिवार उमामहेश्वरस्वामिने नमो नमः चतुर्माच्छादयामि रामराभ्यां गीतं नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि विश्वानारोहयामि गजानारोहयामि सिंहानारोहयामि वृषभानारोहयामि समस्तराजोपचार देवोपचार राज्योपचार पूजां समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वराय पूजितं मया देव परिपूर्णं तदस्तु तेनया महान्यासपूर्वकः सर्पसूक्त सहित एकवार रुद्राभिषेचने सद्यो जातविधानपूर्वक एकवार रुद्राभिषेचनेन भगवान् सर्वात्मकः सर्वं श्री उमामहेश्वर स्वामी देवतान् पादारविन्दार्पयत्मस्तु परमेश्वरार्पणमस्तु करशरणकृतं वा कर्म वा कार्यं वा श्रवणनयनं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्री महादेव शम्भो सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्तिः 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 यद्फलं श्री परमेश्वरार्पणमस्तु।